दक्षिणे गणेशाय नमः। स्ववामभागे त्रिकोणबन्धं कृत्वा केशगन्धं गङ्गावै नमः। एष ते पुष्पं गङ्गावै वंशा भूपरिवार्तेदं गङ्गावै सदा। ॐ नीलवर्णाय विधिमये भागीरथा धीमहि तन्न गङ्गे प्रचोदयात्। ॐ भूर्भुवस्व तत्सवितुर्वरेण्यं भर्गोदेवस्य ॐ धीमहि धियो प्रचोदयात्। ॐ एताभ्यानन्दपुष्पाभ्यां नमो वनस्पतये नमः। पुष्पपुष्पे महापुष्पे सपुष्पपुष्पसम्भवे पुष्पदयावकर्णयतं फट् स्वाहा। इदं तथा पदार्थनिर्गपत्रं हरिमात्रकार्यविद्ये नमः। पतिविराविजातविराधिपुरुष सजातम् इत्यात्मनियग। ॐ भारते गङ्गा यमुना च सरस्वती सरजू गण्डकी पुण्या श्वेतगङ्गा च केशवे भगवती च पाताले स्वस्यगङ्गाजने सदा सर्वासु मनसो द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वदि साक्षिभूतं भवत्रापवत्सत्तरं कुण्डलहारभूषं विद्यायुधर्जितसलिलसहस्रहस्तं रक्तोत्पलाभूषरणी भगवति परेशा प्रातं नमामि महिषासुरदण्डमण्डनं ब्रह्मासुरप्रमुखदैत्यविनाशधक्ष्यं ब्रह्मेन्द्रोद्यमणि महा गुरु विष्णु शुभंकरी शंकरी वरदा माता महादेवी नमस्तुते। सत्य शांति दया क्षमा विश्वेश्वरी स्वरूपमा दुर्गा वसति नाशिनी महादेवी नमस्तुते। एष पुष्पांजलि तारी निवेदन।